चन्द्रकवचं श्रीगणेशाय नमः। विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं। शशी पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं छपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा। अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा। सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकम्। यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत्। यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत्। श्रीचन्द्रकवचं सम्पूर्णम्। चन्द्रमस्तोत्रम्। ॐ श्वेताम्बरः श्वेतवपुः किरीटी। श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रो मृतात्मा वरदः शुशाङ्कः। श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरम्। ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः। सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः। जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः। विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः। दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः। अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः। स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः। कलाधरः कालहेतुः कामकृत्कामदायकः। मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः। क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः। जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः। सुधामयसुरस्वामी भक्तानामिष्टदायकः। भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः। सामगानप्रियः सर्वरक्षकः सागरोद्भवः।
भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःशपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्यजनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः शीताङ्गो शीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् चन्द्रकवचं श्रीगणेशाय नमः विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं सम्पूर्णम् चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं
सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयसुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःशपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः शकलार्तिहरः सौम्यजनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो शीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम्। चन्द्रकवचम्। श्रीगणेशाय नमः। विनियोगः। अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः
पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत्। श्रीचन्द्रकवचं सम्पूर्णम्। चन्द्रमस्तोत्रम्। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयसुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःशपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्यजनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो शीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः
चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वान्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितारको ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् चन्द्रकवचं श्रीगणेशाय नमः विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं सम्पूर्णम् चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः चन्द्रमस्तोत्रं सम्पूर्णम् श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम् चन्द्रबीजमन्त्रः ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः
दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयसुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःशपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्यजनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः शीताङ्गो शीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् चन्द्रकवचं श्रीगणेशाय नमः विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत्
श्रीचन्द्रकवचं सम्पूर्णम्। चन्द्रमस्तोत्रम्। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनम् सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः। सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः। जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः। विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः। दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः। अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः। स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः। कलाधरः कालहेतुः कामकृत्कामदायकः। मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः। क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः। जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः। सुधामयसुरस्वामी भक्तानामिष्टदायकः। भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः। सामगानप्रियः सर्वरक्षकः सागरोद्भवः। भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः। जगत्प्रकाशकिरणो जगदानन्दकारणः। निःशपत्नो निराहारो निर्विकारो निरामयः। भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः। सकलार्तिहरः सौम्यजनकः साधुवन्दितः। सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः। सितच्छत्रध्वजोपेतः सीताङ्गो शीतभूषणः। श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः। दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः। कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः। आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः। करुणारससम्पूर्णः कर्कटप्रभुरव्ययः। चतुरस्रासनारूढश्चतुरो दिव्यवाहनः। विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः। महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः। ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः। द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः। अवदुम्बरनगावास उदारो रोहिणीपतिः। नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः। सकलाह्लादनकरो फलाससमिधप्रियः। एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम्। एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम्। चन्द्रकवचं। श्रीगणेशाय नमः। विनियोगः।
अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं। शशी पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं छपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा। अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा। सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं। यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत्। यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत्। श्रीचन्द्रकवचं सम्पूर्णम्। चन्द्रमस्तोत्रम्। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रो मृतात्मा वरदः शुशाङ्कः। श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरम्। ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः। सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः। जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः। विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः। दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः। अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः। स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः। कलाधरः कालहेतुः कामकृत्कामदायकः। मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः। क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः। जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः। सुधामयसुरस्वामी भक्तानामिष्टदायकः। भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः। सामगानप्रियः सर्वरक्षकः सागरोद्भवः। भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः। जगत्प्रकाशकिरणो जगदानन्दकारणः।
निःशपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्यजनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः शीताङ्गो शीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितारको ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् चन्द्रकवचं श्रीगणेशाय नमः विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं सम्पूर्णम् चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं
ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः। सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः। जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः। विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः। दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः। अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः। स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः। कलाधरः कालहेतुः कामकृत्कामदायकः। मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः। क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः। जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः। सुधामयसुरस्वामी भक्तानामिष्टदायकः। भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः। सामगानप्रियः सर्वरक्षकः सागरोद्भवः। भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः। जगत्प्रकाशकिरणो जगदानन्दकारणः। निःशपत्नो निराहारो निर्विकारो निरामयः। भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः। सकलार्तिहरः सौम्यजनकः साधुवन्दितः। सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः। सितच्छत्रध्वजोपेतः शीताङ्गो शीतभूषणः। श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः। दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः। कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः। आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः। करुणारससम्पूर्णः कर्कटप्रभुरव्ययः। चतुरस्रासनारूढश्चतुरो दिव्यवाहनः। विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः। महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः। ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः। द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः। अवदुम्बरनगावास उदारो रोहिणीपतिः। नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः। सकलाह्लादनकरो फलाससमिधप्रियः। एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम्। एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम्। चन्द्रकवचम्। श्रीगणेशाय नमः। विनियोगः। अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभम्। शशी पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं छपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु
वक्षः पातु निशाकरः, हृदयं पातु मे चन्द्रो, नाभिं शङ्करभूषणः, मध्यं पातु सुरश्रेष्ठः, कटिं पातु सुधाकरः, ऊरु तारापतिः पातु, मृगाङ्को जानुनीषदा, अब्धिजः पातु मे जङ्घे, पातु पादौ विधूषदा, सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः, एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं, यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत्, यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत्। श्रीचन्द्रकवचं सम्पूर्णम्। चन्द्रमस्तोत्रम्। ॐ श्वेताम्बरः श्वेतवपुः किरीटी, श्वेतद्युतिर्दण्डधरो द्विबाहुः, चन्द्रो मृतात्मा वरदः शुशाङ्कः, श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्, नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्, क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः, हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनम्, सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनम्, राकेशं तारकेशं च रोहिणीप्रियसुन्दरम्, ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः, ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः, सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः, जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः, विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः, दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः, अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः, स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः, कलाधरः कालहेतुः कामकृत्कामदायकः, मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः, क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः, जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः, सुधामयसुरस्वामी भक्तानामिष्टदायकः, भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः, सामगानप्रियः सर्वरक्षकः सागरोद्भवः, भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः, जगत्प्रकाशकिरणो जगदानन्दकारणः, निःशपत्नो निराहारो निर्विकारो निरामयः, भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः, सकलार्तिहरः सौम्यजनकः साधुवन्दितः, सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः, सितच्छत्रध्वजोपेतः सीताङ्गो शीतभूषणः, श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः, दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः, कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः, आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः, करुणारससम्पूर्णः कर्कटप्रभुरव्ययः, चतुरस्रासनारूढश्चतुरो दिव्यवाहनः, विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः,
महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितारको ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् चन्द्रकवचं श्रीगणेशाय नमः विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं सम्पूर्णम् चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः चन्द्रमस्तोत्रं सम्पूर्णम् श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम् चन्द्रबीजमन्त्रः ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः
स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत् कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयसुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःशपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्यजनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः शीताङ्गो शीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् चन्द्रकवचं श्रीगणेशाय नमः विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं सम्पूर्णम् चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी
श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयसुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःशपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः शकलार्तिहरः सौम्यजनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो शीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम्। चन्द्रकवचं श्रीगणेशाय नमः। विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं
जपे विनियोगः। शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं, वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं। शशी पातु शिरोदेशं, भालं पातु कलानिधिः। चक्षुषे चन्द्रमाः पातु, श्रुति पातु निशापतिः। प्राणं छपाकरः पातु, मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः, स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु, वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो, नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः, कटिं पातु सुधाकरः। ऊरु तारापतिः पातु, मृगाङ्को जानुनीषदा। अब्धिजः पातु मे जङ्घे, पातु पादौ विधूषदा। सर्वाण्यन्यानि चाङ्गानि, पातु चन्दूखिलं वपुः। एतद्धि कवचं दिव्यं, भुक्तिमुक्तिप्रदायकम्। यः पठेत् शृणुयाद् वापि, सर्वत्र विजयी भवेत्। यः पठेत् शृणुयाद् वापि, सर्वत्र विजयी भवेत्। श्रीचन्द्रकवचं सम्पूर्णम्। चन्द्रमस्तोत्रम्। ॐ श्वेताम्बरः श्वेतवपुः किरीटी, श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रो मृतात्मा वरदः शुशाङ्कः, श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्, नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः, हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनम्, सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरम्, ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः। सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः। जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः। विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः। दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः। अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः। स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः। कलाधरः कालहेतुः कामकृत्कामदायकः। मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः। क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः। जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः। सुधामयसुरस्वामी भक्तानामिष्टदायकः। भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः। सामगानप्रियः सर्वरक्षकः सागरोद्भवः। भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः। जगत्प्रकाशकिरणो जगदानन्दकारणः। निःशपत्नो निराहारो निर्विकारो निरामयः। भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः।
सकलार्तिहरः सौम्यजनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः शीताङ्गो शीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः अवदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो फलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम् चन्द्रकवचं श्रीगणेशाय नमः विनियोगः अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः शमं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषे चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनीषदा अब्धिजः पातु मे जङ्घे पातु पादौ विधूषदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् यः पठेत् शृणुयाद् वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं सम्पूर्णम् चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वन्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः
चन्द्रमस्तोत्रं सम्पूर्णम्। श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम्। चन्द्रबीजमन्त्रः। ॐ श्रां श्रीं श्रौं शः चन्द्राय नमः। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः। सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः। जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः। विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः। दोषाकारो दुष्टदूरः पुष्टिमान् शिष्टपालकः। अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः। स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः। कलाधरः कालहेतुः कामकृत्कामदायकः। मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः। क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः। जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः। सुधामयसुरस्वामी भक्तानामिष्टदायकः। भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः। सामगानप्रियः सर्वरक्षकः सागरोद्भवः। भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः। जगत्प्रकाशकिरणो जगदानन्दकारणः। निःशपत्नो निराहारो निर्विकारो निरामयः। भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः। सकलार्तिहरः सौम्यजनकः साधुवन्दितः। सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः। सितच्छत्रध्वजोपेतः शीताङ्गो शीतभूषणः। श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः। दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः। कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः। आत्रेयगोत्रजोऽत्यन्तविनयः प्रियदायकः। करुणारससम्पूर्णः कर्कटप्रभुरव्ययः। चतुरस्रासनारूढश्चतुरो दिव्यवाहनः। विवस्वान्मण्डलाग्नेयवासो वसुसमृद्धिदः। महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः। ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः। द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः। अवदुम्बरनगावास उदारो रोहिणीपतिः। नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः। सकलाह्लादनकरो फलाससमिधप्रियः। एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम्। एवं नक्षत्रनाथस्य नाम्नामष्टोत्तरं शतम्।